निपातानां द्योतकत्वं वदतां मते दोषम् उद्भाव्य परिहरति भूषणसारे। ननु त्वन्मते अब्राह्मण इत्यादौ तत्पुरुषलक्षण अव्याप्त्यापत्तिः पूर्वपदस्य अनर्थकत्वेन उत्तरपदार्थप्राधान्याभावात्। तद्वत् उपसर्गस्य अर्थवत्वाभावेन प्रातिपदिकत्वाभावात् विभक्तिश्च ततो न स्यात् इत्यत आह। नञ् समासे चापरस्य द्योत्यं प्रत्येव मुख्यता द्योत्यमेव अर्थमादाय जायन्ते नामतः सुपः। अब्राह्मणः इत्यतः नञ् द्योत्यः भेदः। एवञ्च तत्र प्राधान्यं कस्य अस्ति? आरोपितत्वमेव वयं स्वीकुर्मः। आरोपितब्राह्मणत्वानित्यर्थः। एवं ब्राह्मणशब्दस्य एव आरोपितब्राह्मणत्वानित्यर्थः। नञ् आरोपणद्योतकः। एवं नञः द्योत्यार्थः एव अस्ति। एवं उत्तरपदार्थप्रधानः तत्पुरुष इति तत्पुरुषलक्षणं कथम् अब्राह्मणः इत्यत्र घटते। एवञ्च तत्पुरुषलक्षणस्य अव्याप्तिः आपद्यते। पूर्वपदस्य अनर्थकत्वेन। इदानीं पूर्वपदस्य वाचकत्वं नास्ति, अतः अर्थः नास्ति, केवलं द्योत्यार्थ एव अस्ति। एवञ्च उत्तरपदार्थप्राधान्यम् इति कथयितुं न शक्नुमः। उत्तरपदस्यैव अर्थः अस्ति, पूर्वपदस्य अर्थः नास्ति, केवलं तात्पर्यग्राहकमेव पूर्वपदं। तद्वत् उपसर्गस्य अर्थवत्वं नास्ति, उपसर्गाः द्योतकाः। अतः अर्थवत् प्रातिपदिकम् इति अर्थवत्वम् अस्ति चेदेव प्रातिपदिकत्वं भवति। प्रातिपदिकत्वाभावात् कथम् उपसर्गात् विभक्तिप्रत्ययः स्यात् एवञ्च न स्यात् इति सन्देहः। नञ् समासे चापरस्य द्योत्यं प्रत्येव मुख्यता। नञ् समासः अपि तत्पुरुषभेदः। तत्रापि अपरस्य उत्तरपदस्य अर्थस्य प्राधान्यम् इष्यते। एवमेव तत्पुरुषलक्षणं तत्र घटते। तत्र पूर्वपदस्य अर्थः द्योत्यः एव। एवञ्च द्योत्यार्थम् अपेक्ष्य उत्तरपदार्थस्य प्राधान्यम्। एवं पूर्वपदस्य वाच्यार्थः अस्ति न, पूर्वपदस्य द्योत्यार्थम् अस्ति चेत् पूर्वपदस्य द्योत्यार्थापेक्षया उत्तरपदार्थस्य प्राधान्यम् अस्ति तर्हि तत्रापि तत्पुरुषसमासः इति स्वीकर्तुं शक्यते। तत्र भूषणसारे एवम् उच्यते, नञ् समासादौ या उत्तरपदार्थप्रधानता सा द्योत्यमर्थम् आदायैव। नञ् समासे च अपरस्य इत्युक्ते उत्तरपदस्य द्योत्यं प्रत्येव मुख्यता। द्योत्यं पूर्वपदार्थं प्रत्येव मुख्यता प्राधान्यमस्ति। सा द्योत्यमर्थम् आदायैव उत्तरपदार्थता। तमेव अर्थम् आदाय अर्थवत्वात् प्रातिपदिकत्वं। पुनः द्योत्यार्थमादायैव उपसर्गाणामपि अर्थवत्वम्। एवञ्च अर्थवत् प्रातिपदिकम् इत्यत्र वाच्यार्थवत् प्रातिपदिकम् इत्येव नास्ति। वाच्यार्थवद्वा भवतु द्योत्यार्थवद्वा भवतु प्रातिपदिकं भवति। एवञ्च द्योत्यार्थमादाय अर्थवत्वात्
പ്രാതിപതികത്വം. പുനഃ അന്യഥാപി ജ്ഞായത്തെ. കാരണം വസ്തുതസ്തു അവ്യാദാപ്സുപഃ ഇതി ജ്ഞാപകാത് സുവുത്പത്തിഃ ഇതി ഭൂഷണസാരः. അവ്യാദാപ്സുപഃ ഇതി സുപഃ ലുഗ് വിധീയते. एवञ्च तेन ज्ञायते सुप् न भवति तर्हि कथं तत्र अव्यादाप्सुपः इति सूत्रेण विधानम्. अतः अव्यादाप्सुपः इति सूत्रं ज्ञापकं स्वीकृत्य तत्र सुबुत्पत्तिः अस्ति इति ज्ञातुं शक्यते. वार्तिकमपि अस्ति निपातस्य अनर्थकस्य इति. निपातस्य अनर्थकस्यापि प्रातिपदिकत्वम् अस्ति इति वार्तिकात् वा प्रातिपदिकत्वम्. अव्यादाप्सुपः इति ज्ञापकात् सुबुत्पत्तिः भवति. एवञ्च प्रातिपदिकत्वम् अस्ति चेदेव सुबुत्पत्तिः, तर्हि तत्र प्रातिपदिकम् अस्ति इति तेन ज्ञाप्यते. तद्वदेव यदि तत्र द्योत्यार्थस्य प्रातिपदिकत्वनिर्णये हेतुता नास्ति तर्हि, एवञ्च तत्र द्योत्यार्थमादाय प्रातिपदिकत्वं नास्ति चेत् तर्हि निपातस्य अनर्थकस्य इति वार्तिकेन प्रातिपदिकत्वं भवितुमर्हति. अन्यः अपि उपायः अस्ति. कृतस्य समासाश्च इत्यनुक्तसमुच्चयार्थक चकारेण निपातानां संग्रहः इति बोध्यम्. कृतस्य समासाश्च इति सूत्रं द्वितीयं सूत्रं प्रातिपदिकसंज्ञाविधायकम्. अर्थोपधानप्रत्यय प्रातिपदिकमिति प्रथमं सूत्रं. द्वितीयं सूत्रं कृतस्य समासाश्च. तत्र चकारः किमर्थः? चकारः अनुक्तसमुच्चयार्थकः. तेन चकारेण निपातानाम् अपि संग्रहः. एवञ्च येषाम् अर्थवत्वं नास्ति तत्र अपि केषाञ्चित् प्रातिपदिकत्वम् अस्ति. तेषां संग्रहार्थमेव च इति अस्ति. चकारेण एवञ्च निपातानां संग्रहः. एवञ्च तस्मात् युक्तं निपातानां द्योतकत्वं. वाक्यार्थः नास्ति तर्हि निपातानां द्योतकत्वम् एवञ्च सम्भवति. उक्तञ्च आकृत्यधिकरणवार्तिके. मीमांसकानां वार्तिके आकृत्याधिकरण श्लोकवार्तिके एवम् उक्तं चतुर्विधे पदे चात्र द्विविधस्य अर्थनिर्णयः क्रियते संशयोत्पत्तेर्नोपसर्गनिपातयोः. तयोरर्थाभिधाने हि व्यापारो नैव विद्यते. यदर्थद्योतकौ तौ तु वाचकः स विचार्यते इति. तत्र मीमांसकानाम् अपि एवं कथनमस्ति. चतुर्विधे पदे. पदं चतुर्विधं यथा निरुक्ते उक्तं तथा नामाख्यातोपसर्गनिपाताश्च. तत्र चतुर्विधे पदे द्विविधस्य अर्थनिर्णयः. द्विविधस्य अर्थनिर्णयः क्रियते. संशयोत्पत्तेर्न उपसर्गनिपातयोः. तयोरर्थाभिधाने हि व्यापारो न विद्यते. एवञ्च द्वयोः अर्थविचारः एव क्रियते. नामाख्यातयोः अर्थविचारः क्रियते, न तु अपरयोः उपसर्गनिपातयोः. अत्र मीमांसायाम् अत्र
उपसर्गनिपातयोः अर्थः न विचार्यते। तत्र कारणमेव यदर्थद्योतकौ तौ तु वाचकः स एव विचार्यते। यस्य अर्थस्य द्योतकौ उपसर्गनिपातौ स एव वाचकः एवञ्च स एव अत्र विचार्यते, तस्य अर्थः एव अत्र विचार्यते। उपसर्गः स्वसम्बद्धधात्वर्थद्योतकः, निपाताः स्वसम्बद्धस्य अर्थस्य द्योतकः। एवं स्वसम्बद्धस्य अर्थस्य स्वसम्बद्धः इदानीं इवशब्दः अस्ति तर्हि इवशब्दस्य द्योतकत्वमस्ति। एवं येन सम्बध्यते चन्द्र इव मुखम् इत्यत्र इव इति निपातेन युक्तः शब्दः चन्द्रः। एवञ्च चन्द्रशब्दस्य अर्थः चन्द्रपदार्थः अपि अस्ति, चन्द्रपदार्थसदृशः इत्यपि अस्ति। एवञ्च चन्द्रसदृश इत्यर्थे अपि चन्द्रशब्दः अस्ति, परन्तु चन्द्रसदृशः इत्यर्थः इवशब्दयोगे एव भासते। एवञ्च इवशब्दः द्योतकः। एवञ्च तत्र यदि अर्थविचारणा अस्ति तर्हि तत्र चन्द्रशब्दस्य अर्थः, यतः चन्द्रशब्दस्य अर्थः एव अत्र प्रतिपाद्यते, तत्र चन्द्रशब्दस्य चन्द्रसदृशे लक्षणा इत्यादि विचारः क्रियते एव। यत्र निपाताः सन्ति, निपातैः अर्थाः बोध्यन्ते द्योत्यन्ते, तत्र येषाम् अर्थाः सन्ति तत्र शक्तिरस्ति वा लक्षणा अस्ति वा इत्यादि विचार्यते। पुनः उपसर्गः अर्थस्य भेदं करोति, तदपि तत्र उच्यते। उपसर्गेण धात्वर्थो बलादन्यत्र नीयते, प्रहाराहार संहार विहार परिहारवत्। सर्वत्रापि हृञ्धातोः उपसर्गेण योगः। तत्र तस्य धातोः अर्थः उपसर्गेण अन्यत्र नीयते। एवञ्च एतादृशवृत्तोक्तौ उपसर्गपदं निपातोपलक्षणमपि उपसर्गेण धात्वर्थः बलादन्यत्र नीयते। एवञ्च उपसर्गयोगे अर्थभेदः बुध्यते। एवञ्च उपसर्गस्य द्योत्यत्वमस्ति। एवञ्च तत्र उपसर्गेण धात्वर्थः एवञ्च धातुपाठे प्रतिपादितः प्रसिद्धः अर्थः परिवर्त्यते उपसर्गेण, बलाद् अन्यत्र नीयते। उदाहरणमुक्तं तत्र प्रहार आहार संहार विहार परिहारवत्। प्रहरति प्रहारः, संहरति संहारः, विहरति विहारः, परिहरति परिहारः। अत्र सर्वत्रापि एकः एव धातुः, परन्तु अर्थभेदः अस्ति। एकैकस्यापि अर्थभेदः अस्ति। प्रहरति प्रहारः इत्यत्र ताडनमर्थः अस्ति। एवञ्च तादृश अर्थः कथं लिप्यते, पर इति उपसर्गयोगे लिप्यते इति कारणेन वस्तुतः वैयाकरणानां मतेन हृञ्धातोः अर्थः एव भवति तादृशताडनमपि। तादृशताडनस्य प्रकर्षः तत्र द्योत्यते। प्रकर्षः अर्थः प्रकर्षेण ताडयति प्रहरति। समाप्य इति तर्हि संहरति, परन्तु
संयोगेन हरति संहरति पदार्थान् संहरति परमेश्वरः जीवान् संहरति अन्ते एवञ्च अर्थभेदः अस्ति हरति इत्यस्मात् भिन्नः अर्थः संहरति इत्यस्य एवञ्च उपसर्गयोगे विविधाः अर्थाः सम्भवन्ति एवञ्च कश्चित् विहरति उद्याने धनं हरति अजां ग्रामं हरति इत्यादिषु अर्थः भिन्नः अस्ति परन्तु उद्याने विहरति इत्यस्य अपरः अर्थः तत्र अकर्मकः धातुः अपि भवति विघ्नान् परिहरति एवञ्च विघ्नाः न सन्तु इति निश्चयेन पूर्वमपि प्रतिक्रियां करोति विघ्नान् परिहरति एतादृश अर्थाः भवन्ति उपसर्गयोगे एवञ्च विभिन्नाः अर्थाः उपसर्गेण अपि बोध्यन्ते एवञ्च उपसर्गाः बोधकाः इत्युक्ते वाचकाः न अत्र द्योतकाः एवञ्च बोधकत्वं नाम शक्त्या वा द्योतनेन वा एवञ्च क्वचित् धातोः शक्तिरस्ति उपसर्गस्य तु तत्र द्योतकत्वमस्ति शक्तिः न प्रसिद्धा भवति तर्हि उपसर्गयोगे एव अर्थः स्पष्टः भवति एवञ्च वस्तुतः तस्य धातोः विद्यमानस्य अर्थस्यैव उपसर्गेण द्योतनं स्वसम्बद्धार्थबोधकत्वमेव द्योतकत्वम् उपसर्गः स्वपदेन ज्ञायते एवञ्च उपसर्गसम्बद्धस्य धातोः अर्थस्य बोधनं द्योतनम् इत्याशयः अत्र धातोः विषये उक्तं तत्र धातुपदं पदान्तरस्य उपलक्षणं भवति एवञ्च इव इति निपातः चन्द्रादिपदेन साकं प्रयुज्यते तर्हि तत्र तस्य पदस्यापि अर्थं द्योतयति इव शब्दः इति न केवलम् उपसर्गाणां द्योतकत्वं निपातानामपि द्योतकत्वम् अस्ति अनन्तरं भूषणसारः ननु अन्वयव्यतिरेकाभ्यां निपातानां तदर्थवाचकत्वमेव युक्तं बोधकतारूपशक्तेः अभासाच्च किञ्च उक्तरीत्या पठरीत्यादौ धातोरेव कर्तृविशिष्टभावनायां लक्षणा अस्तु तात्पर्यग्राहकत्वमात्रं तिङादेः स्यात् इत्यरुचेः पक्षान्तरम् आह इदानीम् आशङ्कां प्रतिपादयति अन्ये व्यतिरेकाभ्यां निपातानां तदर्थवाचकत्वमेव युक्तम् यतः उपसर्गयोगे अर्थः अन्यः अर्थः ज्ञायते उपसर्गः नास्ति तर्हि न ज्ञायते भवति इत्यत्र अनुभवः अर्थः न ज्ञायते अनुभवति इत्यत्र धातोः अर्थः तत्र अनुभवः ज्ञायते एवञ्च अनु इत्यस्य अन्वये सति अनुभवरूपः अर्थः
अनु इत्यस्य व्यतिरेके अभावे सति सः अर्थः नास्ति। अतः अन्ये व्यतिरेकाभ्याम् अर्थवाचकत्वं तत्र स्वीकरणीयं। निपातानामपि एवमेव चन्द्र इव मुखम् इत्यत्र इव शब्दः अस्ति अतः एव चन्द्रसदृशं मुखम् इति ज्ञायते। यदि इव शब्दस्य व्यतिरेकः भवति चन्द्रः मुखम् इति तर्हि तत्र अभेदः ज्ञायते, सादृश्यं न ज्ञायते। एवञ्च सादृश्यस्य अर्थस्य वाचकः निपातः इति निपातः वाचकः सादृश्यस्य अर्थस्य इति निपातानां वाचकत्वमेव युक्तं। तत्र बोधकतारूपशक्तेः अबाधात् बोधकत्वमस्ति एव, अत एव तत्र चन्द्र इव इति उक्ते सति सादृश्यं चन्द्रसदृशः इति अर्थः ज्ञायते। एवञ्च सादृश्यबोधकत्वम् अस्ति इत्यत्र बाधः नास्ति। एवञ्च तस्य वाचकत्वमेव उचितम्, इव इत्यस्य वाचकत्वमेव उचितं। पुनः किञ्च उक्तरीत्या वैयाकरणैः यथा उक्तं तद्रीत्या वयं चिन्तयामः तर्हि द्योतकत्वमेव अस्ति, स्वसम्बद्धार्थद्योतकत्वम्। एवं तर्हि पचति इत्यत्र ति प्रत्ययः अस्ति। तिप्रत्ययस्य अर्थः कर्ता इति वैयाकरणैः स्वीक्रियते। एवं तर्हि पचति इत्यत्र धातोरेव कर्तृत्वविशिष्टभावना अस्तु। धात्वर्थः भावना व्यापारः, वैयाकरणानां भावना धात्वर्थः, मीमांसकानां तु तत्र तिङर्थः भावना भवति, कर्तार्थः नास्ति, कर्ता आक्षेपे लिप्यते तेषां। परन्तु वैयाकरणानां कर्ता अर्थः, एवञ्च कर्ता इत्यर्थे एव ति इति प्रत्ययः अत्र इति वैयाकरणः। इदानीं पूर्वपक्षः क्रियते, तत्र तिङर्थः कर्ता मास्तु, तिङ् द्योतकः भवतु, कर्तृत्वस्य द्योतकः तिङ्प्रत्ययः अस्तु। एवं कर्तृत्वं कुत्र अस्ति, तत्र धात्वर्थः एव अस्तु। एवञ्च धात्वर्थः कर्तृत्वविशिष्टा भावना, इदानीं पचति इत्यत्र एककर्तृकव्यापारः इति पचधातोः अर्थः अस्तु। तिङ्पदं किमर्थं पचति इत्यत्र तर्हि तिङ्पदं द्योतकं भवति इति स्वीकरणीयम्। एवञ्च एवमपि कथयितुं शक्यते इति कृत्वा तत्र द्योतकत्वे एतादृशरीत्या द्योतकत्वं स्वीकुर्मः तर्हि तत्र अरुचिः अस्ति इति कारणेन अपरं पक्षमाः निपातानां वाचकत्वम् अन्वयव्यतिरेकयोः युक्तं वा न तु तद्युक्तं परेषां मतमेव नः। एवञ्च पूष्णसारः धात्वर्थप्रातिपदिकार्थयोः भेदेन अन्वयो न व्युत्पन्नः इति निपातातिरिक्तविषयं समानाधिकरणप्रातिपदिकार्थयोः अभेदेन अन्वयः इत्यपि तथा इति अगत्या कल्पनीयमिति भावः। यदि एवं तर्हि एवं कल्पनीयं निपातानां वाचकत्वम् अन्यव्यतिरेकाभ्यां पूर्वं व्याख्यातं तद् युक्तमेव। पुनः धात्वर्थप्रातिपदिकार्थयोः भेदेन अन्वयो न व्युत्पन्नः इत्यत्र एवं तर्हि किं स्वीकरणीयं स्यात्,
यदि वाचकत्वम् अङ्गीक्रियते तर्हि वयं द्योतकत्वं स्वीकुर्मः, परन्तु पूर्वोक्तरीत्या यदि वाचकत्वम् अङ्गीक्रियते तर्हि तत्र दोषः उच्यते। तात्वर्थप्रातिपदिकार्थयोः भेदेन अन्वयो न व्युत्पन्नः। इदानीं वाच्यार्थः इति निवादार्थः वाच्यार्थः इति ये वदन्ति तेषाम् एवं तैः एवं वक्तव्यं धात्वर्थ निपाद व्यतिरिक्तप्रातिपदिकार्थयोः भेदेन अन्यबोधो न व्युत्पन्नः इति कार्यकारणभावः परिष्कर्तव्यः। तद्वत् समानाधिकरणप्रातिपदिकार्थयोः अभेदान अन्वयः इत्यत्र समानाधिकरण निपात अतिरिक्तप्रातिपदिकार्थयोः अभेदेन अन्वयः इत्यपि अगत्य कल्पनीयम्। तत्र भूषणकाले नत्विति निपातानां वाचकत्वम् अन्वयव्यतिरेकयोः युक्तं वा न तु तद् युक्तं परेषाम्। एवञ्च नैयायिकोक्तं प्रादिचादिवैषम्यम् इति भावः। नैयायिकाः निपातानां वाचकत्वम् उपसर्गाणां द्योतकत्वम् एवञ्च निपात उपसर्गयोः वैषम्यं वाचकत्वे वैषम्यं स्वीकुर्वन्ति, अर्थवत्वे वैषम्यं ते स्वीकुर्वन्ति। तेषां प्रादेः उपसर्गाः द्योतकाः, चादेः निपाताः वाचकाः। एवं नैयायिकोक्तं प्रादिजातिवैषम्यं न तु युक्तं, न युक्तमिति अस्माकं पक्षः। यत्तु सर्वेषां निपातानां वाचकत्वे अर्थवत्सूत्रेणैव तेषां प्रातिपदिकत्वसम्भवात् निपातस्य अनर्थकस्य इति विधिवैयर्थ्यं सर्वेषां द्योतकत्वे च अनर्थकस्य यदि व्यर्थं तथा च केचित् द्योतकाः केचित् वाचकाः इत्यभ्युपेयमिति। तत्र कस्मात् एवं वाचकत्वं द्योतकत्वम् इति उभयं स्वीक्रियते इति चेत् तत्र उच्यते निपातानां वाचकत्वे अर्थवत्सूत्रेण अर्थवदभावप्रत्ययप्रातिपदिकम् इति सूत्रेण निपातस्य प्रातिपदिकत्वं सिद्ध्यति। एवं तर्हि निपातस्य अनर्थकस्य इति वार्तिकं व्यर्थं स्यात्। सर्वेषां द्योतकत्वे च अनर्थकस्येति व्यर्थं निपातानां तत्र निपातस्य अनर्थकस्य इति न वक्तव्यं, निपातस्य अर्थवत्वम् अनर्थकत्वं च उभयम् अस्ति चेदेव निपातस्य अनर्थकस्य इति वचनं युक्तम्। अन्यथा निपातस्य इत्येव वक्तव्यं, निपातस्य अनर्थकस्य इति न वक्तव्यं। यदि निपातस्य अर्थवत्वम् अस्ति तर्हि अर्थवद्भावप्रत्ययप्रातिपदिकमिति सूत्रेण प्रातिपदिकत्वं भवति। यदि निपातानाम् अर्थवत्वं नास्ति तर्हि निपातस्य इत्येव वक्तव्यं। यदि अनर्थकाः अर्थवन्तश्च पृथक्
निपाताः न सन्ति चेत्। एवञ्च अत्र निपातस्य अनर्थकस्य इति विशेषणेन ज्ञायते। अनर्थकाः अपि निपाताः सन्ति। एवञ्च केषाञ्चित् द्योतकत्वम् अनर्थकानां वाचकत्वरहितानां निपातानां द्योतकत्वं स्वीकर्तव्यम् इति अभ्युपेयम्। एवञ्च केचित् निपाताः वाचकाः, केचित् निपाताः द्योतकाः इति स्वीकर्तव्यम् इति। तद् स्वीकर्तुं शक्यते वा? एतादृशं मतं नैयायिकानां मतं स्वीकर्तव्यं वा? तन्न। एवं हि चादयो द्योतकाः प्रादयो वाचकाः इति वैपरीत्यावारणात्। एवं तर्हि चादयो द्योतकाः प्रादयो वाचकाः इति वैपरीत्यम् अपि स्यात्। वैपरीत्यस्य अवारणं सर्वथा अनर्थकानां पादपूर्णमात्रार्थम् उपात्तानां संग्रहाय वार्तिकारम्भस्य कैयटादौ स्पष्टत्वाच्च। किमर्थं तत्र वार्तिके निपातस्य अनर्थकस्य इति कथनं, वार्तिके निपातस्य अनर्थकस्य इति कथनं सर्वथा अनर्थकानां निपातानां प्रातिपदिकसंज्ञा सिद्ध्यर्थम्। सर्वथा अनर्थकाः निपाताः सन्ति वा? कमीमिद्युति पदपूरणाः इति निरुक्ते उक्तमस्ति। तद्वयं जानीमः। च वै तुहि इत्यादयः निपाताः पादपूर्णार्थं प्रयुज्यन्ते, तत्र तेषाम् अर्थाः न सन्ति। तादृशानां संग्रहाय, तादृशानामपि प्रातिपदिकेषु संग्रहाय, प्रातिपदिक साधनाय वार्तिकम् आरब्धमिति कैयटादयः वदन्ति। कैयटस्य प्रदीपे महाभाष्यव्याख्याने एवं तत् स्पष्टमपि भवति। पुनः तस्य वार्तिकस्य प्रत्याख्यातत्वात् वार्तिकं तदपि प्रत्याख्यातम्। अतः तादृश वार्तिकं स्वीकृत्य केचित् निपाताः अर्थवन्तः, केचित् निपाताः द्योतकाः इति स्वीकर्तुं न शक्यते। भाष्यकारेण वार्तिकं तत् प्रत्याख्यातम्। एवञ्च नैयायिकानां मतमेव अत्र खण्डितमस्ति। एवञ्च परेषां यत् मतं तद् न युक्तम्। एवञ्च परेषाम् इत्युक्ते मीमांसकानामपि सङ्ग्रहः भवति। एवञ्च नैयायिकानां मीमांसकानां च मतं न युक्तम् इत्याशयः। पुनः भूषणसारे केवलवृक्षशब्दात् समुच्चयाबोधात् चकारश्रवणे तद्बोधात् चकार एव तद्वाचको न द्योतकः। किंच द्योतकत्वे पदान्तराणां तत्र शक्तिः कल्प्य चकारादेर्द्योतकत्वशक्तिश्च कल्प्येति गौरवं स्यादिति हि समुच्चयाधिकरणे स्थितं। तदपि न युक्तमिति भावः। केवलवृक्षशब्दात् समुच्चयबोधात् समुच्चय अबोधात्, समुच्चयस्य बोधो नास्ति। वृक्षः इत्युक्ते समुचितवृक्षः इति बोधः नास्ति। केवलं वृक्षपदार्थः बुध्यते। एवञ्च चकारश्रवणे एव समुच्चयः अर्थः तत्र बुध्यते। वृक्षश्च इत्युक्ते समुचितवृक्षः इत्यर्थः बोधः। केवलं वृक्षशब्दस्य उच्चारणे प्रयोगे एवञ्च समुच्चयः अर्थः न दृश्यते, न बुध्यते। अतः चकार एव
तद्वाचकः समुच्चयस्य वाचकः चकारः न तु समुच्चयस्य द्योतकः। किञ्च द्योतकत्वे पदान्तराणां तत्र शक्तिः कल्प्य एतत् सर्वं एवं मीमांसकानां मतमेव। तेषां मते द्योतकत्वे पदान्तराणां तत्र शक्तिः कल्प्य चन्द्र इव इत्यत्र इव शब्दस्य द्योतकत्वमस्ति। चन्द्रशब्दस्यैव चन्द्रसदृशः इत्यर्थः इति स्वीक्रियते तर्हि चन्द्रशब्दस्य चन्द्रपदार्थे शक्तिः स्वीकर्तव्या कल्पनीया यथा इदानीमपि एवमेव अस्ति, सर्वैरपि अङ्गीकृता शक्तिरस्ति तत्र। परन्तु तत्र चन्द्रसदृशः इत्यर्थे चन्द्रसदृशेपि शक्तिः कल्पनीया। पुनः चकारादेर्द्योतकत्वशक्तिश्च कल्प्य। चकारादेः वाचकत्वशक्तिः न द्योतकत्वशक्तिः इदानीं कल्प्या स्यात्। एवं गौरवम् इति समुच्चयाधिकरणे मीमांसायां स्थितं। तदपि न युक्तम्। अनन्तरं भूषणसारे उच्यते तथा हि अन्वयव्यतिरेकौ तात्पर्यग्राहकत्वेन अपि उपयुक्तौ। खडादिपदानामेव समुचिते लक्षणा तात्पर्यग्राहकः प्रकरणादिवत् चादिरिति स्वीकारात् न शक्तिद्वये कल्पनापि। शक्तिद्वयं कल्पनीयमिति पूर्वमुक्तं मीमांसकैः। चन्द्रशब्दस्य चन्द्रपदार्थे शक्तिः अस्ति, एका शक्तिः, एवञ्च अपरा शक्तिः चन्द्रसदृशे कल्पनीया, एवञ्च शक्तिद्वयं कल्पनीयमिति तैः उक्तम्। अन्वयव्यतिरेकौ यथा शक्तिग्राहक एव न तात्पर्यग्राहकत्वेन अपि अन्वयव्यतिरेकौ उपयुक्तौ। अतः खडादिपदानामेव समुचिते लक्षणा अस्ति इति स्वीक्रियताम्। तात्पर्यग्राहकः प्रकरणादिवत् चादिः। गङ्गायां घोष इत्यत्र प्रकरणवशात् गङ्गातीरे इत्यर्थः यथा बुध्यते प्रकरणादिवशात् तद्वदेव चकारेणापि एवञ्च लक्षणा ज्ञातुं शक्यते। एवञ्च चन्द्रसदृशे लक्षणा भवति चकारः तात्पर्यग्राहकः इति स्वीक्रियताम्। एवं तर्हि शक्तिद्वयकल्पना न अपेक्षिता अस्ति। अस्माकं लक्षणाग्रहदशायां बोधात् तत्कार्यकारणभावः आवश्यकः। एवं शक्तिग्रहस्यापि इति पक्षद्वयेपि कल्प्यान्तराभावेन अन्यत् किमपि न कल्पनीयमिति गौरवाभावात् उभयमपि युक्तम्। अस्माकम् उभयमपि युक्तम् इति इत्येव अभिमतम्। अत एव सवाचको विशेषाणाम् असम्भवात् द्योतकोऽपि वा इति वाक्यपदीयं सङ्गच्छते। सवाचको विशेषाणाम् अर्थविशेषाणां वाचकः सः अथवा द्योतकः अपि वा। एवञ्च अर्थविशेषाणां वाचकत्वमपि सम्भवति, द्योतकत्वं वा स्वीकर्तव्यम् इति वाक्यपदीयमपि अस्ति। एतदेव अस्माकं मतम्। दर्शनान्तरीयरीत्या वाचकत्वमेव द्योतकत्वमेवेति नियमस्तु न युक्त इति ध्वनेन्नाह मतमेव नः इति। अस्माकं मतं वाचकत्वं इति न, वस्तुतः द्योतकत्वम्
इति वयं स्वीकुर्मः। परन्तु वैयाकरणैः निपात उपसर्गाः अपि निपाताः, उपसर्गाणां द्योतकत्वम् अङ्गीक्रियते, उपसर्गातिरिक्तनिपातानां वाचकत्वं द्योतकत्वं वा इति। परन्तु द्योतकत्वमेवेति भट्टोजिमतम्। एवं दर्शनान्तरीयरीत्या इत्युक्ते नैयायिकरीत्या तत्र विभागः कल्प्यते, नियमः पृथक् पृथक् स्वीक्रियते। कथं? निपाताः वाचकाः, प्रादेः द्योतकाः, एतादृशनियमः न युक्तः इति भट्टोजिदीक्षितस्य मतम्। अतः द्योतकत्वम् एव अस्तु नाम, द्योतकत्वं वा अस्तु वाचकत्वं वा अस्तु, उपसर्गाः द्योतकाः, निपाताः वाचकाः इति भेदकल्पना मास्तु इत्याशयः। पर्यवसितम् उपसंहरन्नाह निपातत्वं परेषां यद् तदस्माकमिति स्थितिः। व्यापकत्वात् शक्ततायाः तु अवच्छेदकम् इष्यते। भूषसारे कारिकावतारिता इदानीं पुनः तत्र व्याख्यानं क्रियते। परेषां यन्निपातत्वम् असत्वार्थकत्वे सति चादगिणपठितत्वं शक्तिसम्बन्धेन निपातपदवत्वं वा उपाधिर्जातिर्वा तदेव अस्माकमपि। परन्तु सामान्यधर्मे प्रमाणानां पक्षपातात् शक्तता द्योतकता वा तदवच्छेदेनैव कल्प्येति नैयायिकोक्तं प्रातिचाद्योर्वैषम्यम् अयुक्तमित्यर्थः। पुनः भूषणसारः व्यापकत्वात्, तत्र व्यापकत्वात् शक्ततायाः तु अवच्छेदकमिष्यते इति। व्यापकत्वात् इत्यत्र सामान्यत्वात् इत्याशयः। शक्ततायाः उपलक्षणं द्योतकतायाः वा इति द्रष्टव्यम्। एवञ्च व्यापकत्वात् शक्ततायाः व्यापकत्वात् शक्ततायाः अवच्छेदकत्वं वा द्योतकतायाः वा द्योतकता वा अवच्छेदिका इति स्वीकर्तव्यमिति। एवञ्च निपातत्वं, किं निपातत्वं नाम? निपातत्वं चादयोस्त्वे निपाताः इति अधिकृत्य चादयोसत्वे इति विधानात् असत्वार्थकत्वे सति अद्रव्यार्थकत्वे सति चादिगणपठितत्वं निपातत्वं। तद् लक्षणं, निपातलक्षणं नैयायिकानामपि स्वीकार्यम्। अतः शक्तिसम्बन्धेन निपातपदवत्वम् एव तत्र स्वीक्रियताम्। अन्यथा उपाधिर्वा जातिर्वा इति स्वीक्रियताम्। तत्सर्वमपि अस्माकमपि इष्टं भवति। इदानीं मीमांसकाः निपातानाम् उपसर्गाणां च वाचकत्वम् अङ्गीकुर्वन्ति, नैयायिकाः निपातानां वाचकत्वम् उपसर्गाणां द्योतकत्वं च अङ्गीकुर्वन्ति। परन्तु निपातत्वेन वाचकत्वमस्तु,
तत्र उपाधिर्वा अस्तु यत्र जात्यतिरिक्ते धर्मे उपाधिव्यवहारः अस्ति नैयायिकानां प्रायेण तदपि स्वीकर्तुं शक्यते। जातिः वा भवतु अथवा उपाधिर्वा भवतु चिन्ता नास्ति। परन्तु प्रमाणानां सामान्यधर्मे पक्षपातात् निपातानां प्रादीनाञ्च वाचकत्वं सम्भवति, तद्वत् द्योतकत्वमपि सम्भवति। तर्हि शक्तता द्योतकता वा तत्र अवच्छेदिका भवतु, वैषम्यं नोचितम्। अतः तत्र लक्षणं व्यापकं भवति। व्यापकम् इत्युक्ते वाचकत्वं निपातानाम् अपि भवति, प्रादीनामपि भवति। वस्तुतः प्रादयः अपि निपाताः, एवञ्च प्राद्य अतिरिक्तनिपाताः वाचकाः, प्रादयः द्योतकाः इति वैषम्यं न युज्यते। यतः सामान्यतया उभयत्रापि वाचकत्वं वा द्योतकत्वं वा सम्भवति इत्यतः। अतः शक्ततायाः अवच्छेदकत्वं स्वीक्रियतामित्यत्र शक्ततायाः वा द्योतकतायाः वा अवच्छेदकत्वं स्वीकर्तव्यम्। एवञ्च निपाताः उपसर्गाश्च उपसर्गसहिताः निपाताः शक्ताः अर्थवाचकाः इति वा अस्तु, निपाताः उपसर्गसहिताः द्योतकाः वा इति पक्षः अस्तु। वैषम्यं मास्तु। प्रादयः द्योतकाः तथा अन्ये निपाताः वाचकाः इति वैषम्यं न स्वीक्रियताम् इत्याशयः। एवम् अत्र निपातार्थनिर्णयः भूषणसारे समाप्तः।